द्वितीय स्कंदः अथ चतुर्थोऽध्यायः फोर्थ चैप्टर रागं मोहनम् सूत उवाच वैयासकेरिति वचः तत्त्वनिश्चयमात्मनः उपधार्य मतिं कृष्णे औत्तरे यः सतीं व्यधात् आत्मजाया सुतागारवशुद्रविनबन्धुषु राज्ये जाविकले नित्यं विरूढां ममतां जगौ अप्रच्यचे ममेवार्तं यन्मा पृच्छत सत्तमाः कृष्णानुभावश्रवणे श्रद्ददानो महामनाः संस्थाविख्याय सन्न्यस्य कर्मत्रैवर्गिकं च यत् वासुदेवे भगवती आत्मभावं दृढं गतः राज उवाच समीचीनं वचो ब्रह्मन् सर्वज्ञस्य तवानघ तमो विशीर्यते मह्यं वरे कथयतः कथाया भूय एवं वित्सामि भगवान् आत्ममायया यथैदं सृजते विश्वं दुर्विभाव्यं मदीश्वरे यथा गोपायति विभुः यथा संयच्छते पुनः यां यां शक्तिमुपाश्रित्य पुरुषक्तिः परः पुमान् आत्मानं क्रीडयन् क्रीडन् करोति विकरोति च नूनं भगवतो ब्रह्मण्यनेहे अद्भुतकर्मणः दुर्विभाव्यं विभाति कविभिश्चापि चेष्टितं यथा गुणां स्वप्रकृतेः युगपत्क्रमशोऽपि वा विभक्तिभूरिशस्त्वेकः कुर्वन् कर्माणि जन्मभिः विचिकित्सितमेतन्मे ब्रवीतु भगवान् यथा शाब्दे ब्रह्मणि निष्ठातः परस्मिन् सद्भवान् खलु सूत उवाच इत्युपामन्त्रितो राज्ञा गुणानुकथने हरेः ऋषिकेशमनुस्मृत्य प्रतिवक्तुं प्रचक्रमे श्रीशुक उवाच नमः परस्मै पुरुषाय भूयसे सतुद्भवस्थाननिरोधलीलया गृहीतशक्तित्रितयाय देहिनाम् अन्तिर्भवायानुपलक्ष्य वर्त्मने भूयो नमः सद्वृद्धिरच्युते ससाम् असम्भवायाखिल सत्त्वमूर्तये पुंसा पुनः पारमहंस्य आश्रमे व्यवस्थितानामनुमृग्यदासुषे नमो नमस्ते ऋषभाय सात्वदाम् विदूरकष्टाय मुहुः निरस्तसाम्यातिशयेन राधसा स्वदामनि ब्रह्मणि नम्स्यते नमः यत्कीर्तनं यत्स्मरणं यदीक्षणं यद्वन्दनं यच्छ्रवणं यदर्हणं लोकस्य सद्यो विदुनोति कल्मषं तस्मै सुभद्रश्रवसे नमो नमः विचक्षणाय चरणोपसादनात् सङ्गं युधस्योभयतोऽन्तरात्मनः विन्दन्ति हि ब्रह्मगतिं गतक्लमाः तस्मै सुभद्रश्रवसे नमो नमः तपस्विनो दानपरा यशस्विनो मनस्विनो मन्त्रविदः सुमङ्गलाः क्षेमं न विन्दन्ति विनाय दर्पणम् तस्मै सुभद्रश्रवसे नमो नमः किरातहूनान्द्रपुलिन्दपुल्कसा हाबीरकङ्कायमनाकसादयः येन्ये च पापायुपाश्रयाश्रयाः शुद्ध्यन्ति तस्मै प्रभविष्णवे नमः स एषात्मात्मवतामधीश्वरस्त्रीमयो धर्ममयस्तपोमयः गतव्यलीकैरज शङ्करादिभिः वितर्क्यलिङ्गो भगवान् प्रसीदताम् श्रियःपतिर्यज्ञपतिः प्रजापतिः प्रियापतिर्लोकपतिर्धरापतिः पतिर्गतिश्चान्दकवृष्टिसात्वता प्रसीदता मे भगवान् सतां पतिः यदङ्ग्र्यविद्यानसमाधिदौ तया धियानुपश्यन्ति हि तत्त्वमात्मनः वदन्ति चैतत्कवयो यथा रुचं समे मुकुन्दो भगवान् प्रसीदता प्रचोदितायेन पुरा सरस्वती पितन्वदारस्य सतीं स्मृतिं हृदि स्वलक्षणा प्रादुरभूत् किलास्यतः समे ऋषीणा वृषभ प्रसीदता भूतैर्महद्भिर्यैमाः पुरो विभुः निर्माय शेते यदनुमूषुः पूरुषः मुङ्क्ते गुणान् षोडश षोडशात्मकः सोऽलङ्कृशिष्ट भगवान् वचांसि मे नमस्तस्मै भगवते वासुदेवाय वेदसे पपुर्ज्ञानमयं सौम्यायन्मुखाम्बुरुहासवम् एतदेवात्मभूराजन्नारदाय विपृच्छते वेदगर्भोऽभ्यलात् साक्षात् यदाह हरिरात्मनः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वितीयस्कन्धे चतुर्थोऽध्यायः श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द प्रेमिकेन्द्र सद्गुरुनाथ महाराज की जय।